ॐ शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयज्ञयागवर्णनं च। दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पृतुसुस्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम्। यज्जन्म यज्जन्मनि प्रमुदिताः क्रतुतुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटं ममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः। चक्रोत्थते शमतपोबल निस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम्। कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्ष विशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्प मुदीक्ष्य त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा। भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसन्त्वित जुषाद्वमिति ब्रुवाणः। त्वौ विस्मयेन परितः सुवता मथैषां प्रादर्शय स्वपरिचारककान्तराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीताम्। दृष्टोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु रतिलालनयारजोन्धः नात्याधृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत् तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतान् व्यमानीत्।
क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षः देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यम् त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद् विमुखैरसूय त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचित्रस निलीनमत्तेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यान्निमग्नमिव रूपरसायनेते तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवान्नसिदरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राजञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युच्छिष्यत्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्ता प्रसन्न हृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढाम वृणोन्महात्मा अन्ते भवत्पुरुषनीत विमान यात्तः
मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालन लोलधिस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनि सुतः सवेन नामा तद्दोषौ मतिः स राज्यवर्यः त्वत्पादे विहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेणः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौसीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूतोऽध्यैः परिणुत भावि भूरि वीर्यः वेनार्त्या कबलितसम्पदन्धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुमधुहस्त्वम् आत्मानैयजति मखैस्त्वयित्रिधामन् आरब्धे शततमवाजि मेधयागे स्पर्धालुशतमख एत्यनीचवेषः हृत्वाश्वन् तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपु मैक्षथा स्वयं स्वम् तद्दत्तौ वरमपुलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखेदि दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्ताधृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम
अष्टादशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम्। पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतधृतौ। प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव। पितुः शिशुक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते। पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्। तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः। प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद् भक्ततमस्तवम्। स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुक्तं समाः। भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता। तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः। पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवदात्मताययौ। कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः। विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः। प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः। भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा। अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं। सुतोस्तु दक्षो ननु तत्क्षणाश्च मां प्रयस्यथेत्यन्यगदो मुदैव तान्। ततश्च्युते रोधिनस्तरून् क्रुधो दहन्तो द्रुहिणेन वारिताः। द्रुमैश्च दत्तान् तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे। अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया। अवापुरा नन्दपदं तथाविधः त्वमीश वातालय नाथ पाहि माम्। इति श्रीमन्नारायणीये प्रचेतसकथानुवर्णनं नाम एकोनविंशदशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति तमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। सर्वं श्रीकृष्णार्पणमस्तु।